चत्वारि द्वे छ लेखनकौशलस्य सिद्धान्तः मात्रा अनुस्वारः मकारः ह्रस्वः दीर्घः विसर्गः ऊष्म अल्पप्राण महाप्राण यकार जकार वकार इत्यादयः प्रारंभे ध्वनिस्वरूपम् अक्षरस्वरूपम् उच्चारणस्वरूपं च सम्यक् ज्ञात्वा तत्पश्चात् लेखनाभ्यासः करणीयः। भाषाकौशलेषु कठिनतमं कौशलं लेखनं। पठने लिपिस्वरूपं विज्ञाय उच्चारयितुं शक्यते, किन्तु लेखने आभ्यां द्वाभ्यां क्रियाभ्यां सह आकृतीनामनुसारं हस्तयोः प्रसरणं सहनेन सावधानेन ततदाकृतीनां लेखनं च विधेयं भवति। क मात्रा वर्णान् पञ्चसु विभागेषु स्वर काल स्थान बाह्याभ्यन्तरप्रयत्नौ प्रतिपादयते, येषु कालतः मात्राज्ञानमेव महत्त्वपूर्णाः वर्तते। ह्रस्व दीर्घप्लुत इति विवेचनमेव मात्राख्ये प्रतिष्ठितः। अत्र एकमात्रे भवेत् ह्रस्वो द्विमात्रे दीर्घ उच्यते, त्रिमात्रस्तु प्लुतो ज्ञेयो व्यञ्जनं चार्धमात्रिकम्। एतेन स्पष्टं भवति यत् वर्णानां स्वरोच्चारण कालो लक्ष्यते, तथा च मात्रिक द्विमात्रिक त्रिमात्रिकाणां क्रमिक ह्रस्व दीर्घप्लुतानां ज्ञानं भवति। निषेधकालपरिमित अकारतः लृकार पर्यन्तं स्वराः ह्रस्वसंज्ञकं भवति, तैः द्विगुणित कालपरिमित आकारतः औकार पर्यन्तं दीर्घसंज्ञकं भवति, एवं निषेधाकालत्रय परिमित प्लुत संज्ञको भवति। मात्रोच्चारणविषये पाणिनीयशिक्षायां चाषस्तु वदने मात्रां द्विमात्रं चैव वायसः शिखिरोति त्रिमात्रं तु नकुलस्त्विर्धमात्रकम्। अर्थात् नीलकण्ठनामकः पक्षिविशेषः एकमात्रिकं ह्रस्वनादं करोति, काकः द्विमात्रिकं दीर्घनादं करोति, मयूरः त्रिमात्रिकं प्लुतनादं करोति, नकुलः अर्धमात्रिकं नादं करोति। याज्ञवल्क्यशिक्षायां मात्राकालनिरूपणं तु निषेध परिमित विद्युत्कान्तिरूपेण कृतमस्ति। यथा निषेधे मात्राकालः स्यात् विद्युत्कालस्तथा परे अक्षरातुल्ययोगा च मति स्यात् सोमशर्मणः। सूर्यस्य रश्मिषु दृश्यमान धूलिकणानां स्पन्दने व्यतीतो समयः अणुमात्रारूपेण चर्चितः, येषां चतुर्गुणमात्राकालः भवति। यथा सूर्यरश्मिकणिका यत्र दृश्यते, अणुत्वस्य तु सा मात्रा मात्रा च चतुरार्णवा। एवं च अत्र एकमात्रिकवर्णस्योच्चारणे मने संभावते अभिव्यक्तयाम् एक अणुमात्र, कंठे द्वयणुमात्रा, जिह्वाग्रे त्रयणुमात्रा, मुखातु बहिर्गमने चतुः अणुमात्र अपेक्षिता भवति। यथा मानसं चाणवं विद्यात् कंठे विद्यात् द्विराणवं, त्रिराणवं तु जिह्वाग्रे निःसृतं मात्रिकं विदुः। व्यासशिक्षायाम् अङ्गुलीस्फोटनं यावान् तावान् कालस्तु मात्रिकः मन्यन्ते। अधुना समये तु एकसेकेण्डम् एकमात्रिकं, द्विसेकेण्डं द्विमात्रिकं, त्रिसेकेण्डं त्रिमात्रिकं रूपेण व्यवहृतज्ञानमेव अनुसरणीयम्। अमात्रो एकमात्रो वा ह्रस्वः, द्वे दीर्घो द्विस्तावान् दीर्घः द्विमात्रे दीर्घः द्वेदीर्घ इति। तिस्रः प्लुत उच्यते स्वरः त्रिः प्लुतः। ह्रस्वं दीर्घ तथा वृद्धमभिगीतं तु समयाः। वैदिकाभरणकारस्तुः शरादिबद् दूरगामित्वात् प्लुत इत्युच्यते। महर्षिपाणिनिमहोदयस्तु उकालो अच् ह्रस्व दीर्घ प्लुतः उश्च उद्विश्च उश्च वः कालो इव कालो यस्य सो अच् क्रमात् ह्रस्व दीर्घ प्लुत संज्ञः स्यात्। अत्र कालशब्दो मात्राकालसदृशे लाक्षणिकः। कुकुटस्य कुकुकू शब्दे क्रमशः एकमात्रा ह्रस्वः, द्विमात्रा दीर्घः, त्रिमात्रा प्लुतानां स्पष्ट आरोहस्य प्रतीतो भवति। स्वराणां त्रिप्रकाराः ह्रस्व दीर्घ प्लुत रूपैः भवन्ति। स्वराणामुच्चारणेषु यदि एकमात्रायाः समये व्यतीते सति तां ह्रस्वः, द्विमात्रायाः समये व्यतीते सति तान् दीर्घ आ, एवञ्च त्रिमात्रायाः समये व्यतीते सति तान् प्लुत आ। त्रिप्रकारकाः स्वराः पुनः उदात्तानुदात्तस्वरितभेदेषु विभाजिताः भवन्ति। अन्ते एतेषां सर्वे प्रकारकाणां स्वराणाम् अनुनासिक अननुनासिक द्वौ भेदौ भवतः। अनुनासिकं तं स्वरं कथ्यते यस्योच्चारणे नासिक्याः सहायता गृह्यते, यथा इ, ओम्, तथा च यस्योच्चारणे नासिक्याः सहायता न गृह्यते तान् स्वरान् अननुनासिकः कथ्यन्ते, यथा या। ख अनुस्वारः। अनुस्वारः स्वरम् अनु पश्चात् भवतीत्यनुस्वारः। स्वरान् अकारादीन् अनुलक्षीकृत्य प्रवर्तत इत्यन्वर्थः संज्ञात्वं प्राप्तः अनुस्वारः। अनुस्वारः शिरोबिन्दुः अनुस्वारयमाश्च नासिका स्थानमुच्यते। ऋग्वेदप्रातिशाख्यानुसारेण अनुस्वारो व्यञ्जनः वा स्वरो वा। सूत्रकारानुसारेण सत्यमेतद्यदि नामानुस्वारस्य स्वरूपं न कथितं स्यात्, तस्मात् स्वरव्यञ्जनातिरिक्तमन्यद्वर्णान्तरमेतदित्येताख्योपनपरमेवैतत्सूत्रमिति सिद्धान्तितम्। अतः अनुस्वारः आगमरूपे यथा यशांसे पयांसे, अनागमरूपे यथा आक्रंस्यते। ग मकारः। ञमगणनानां नासिका च
एते अनुनासिकाः वर्णाः सन्ते। आभ्यन्तरप्रयत्ने तु स्पर्शस्थाने स्पृष्टप्रयत्नः भवते। बाह्यप्रयत्ने तु अल्पप्राणसंवाराः, नादाः, घोपाश्च। घ ह्स्वः एकमात्रे भवेत् हुस्वो। नीलकण्ठनामकः पक्षिविशेषः एकमात्रिकं हुस्वनादं करोते। निषेधकालपरिमित अकारतः लृकारपर्यन्तं स्वराः हुस्वसंज्ञकं भवते। अधुना समये तु एकसेकेण्डम् एकमात्रिकं। न दीर्घः द्विमात्रे दीर्घ उच्यते। द्विगुणित कालपरिमित आकारतः औकारपर्यन्तं दीर्घसंज्ञकं भवते। द्विसेकेण्डं द्विमात्रिकं। च विसर्गः पार्श्वे बिन्दुः विसर्गकः। अघोषहकार एव विसर्जनीयः स्यात्। पूर्वान्तसंस्थानो विसर्जनीयः। विसर्गस्य लोकप्रसिद्धलक्षणं यथा शृङ्गवत् बालवत्सस्य कुमारीस्तनयुग्मवत् नेत्रवत् कृष्णसर्पस्य सः विसर्गः उद्दीरितः इति प्रातिशाख्ये उदाहृतः। प्रकृतश्लोके पञ्जिकाभाष्यकारानुसारेण अनुस्वारो विसर्गश्च स्वरात् परौ तु तिष्ठतः। अनुस्वारो शिरोबिन्दुः पार्श्वे बिन्दुः विसर्गकः। आधुनिकध्वनिवैज्ञानिकाः हकारस्य द्वौ रूपौ मन्यन्ते। प्रथम अघोषः, द्वितीयः सङ्घोषः। तयोरघोषहकारम् एव विसर्जनीयः भवते। तैत्तिरीयप्रातिशाख्यानुसारेण अयं विसर्जनीयः स्वपूर्ववर्ती स्वरस्यान्तभागस्य सादृश्यमेव उच्चारणस्थानेन उच्चारितो भवते। पूर्वान्तसंस्थानो विसर्जनीयः। ऋक् प्रातिशाख्ये विसर्जनीयम् ऊष्मध्वनिः कथ्यते। छ ऊष्म ऊष्मः चत्वारः। शः वर्तते। ज अल्पप्राण यबरल वर्गाणां यणश्चाल्पप्राणाः अर्थात् वर्गाणां प्रथम तृतीय पंचम एवं यण् एते अल्पप्राणाः प्रयत्नाः सन्ते। झ महाप्राण द्वे चत्वारि वर्गाणां द्वितीयचतुर्थों शलश्च महाप्राणाः। वर्गाणां द्वितीयवर्णाः छ चतुर्थवर्णाः तथा च शलः ह एते महाप्राणाः प्रयत्नाः सन्ते। ञ यकार यण् प्रत्याहारस्य वर्णः। तालुस्थानीयः अन्तःस्थस्थाने ईषत् स्पृष्टः आभ्यन्तरप्रयत्नः। बाह्ये तु अल्पप्राणसंवाराः, नादाः, घोषाः। ट जकार तालुस्थानीयजकारस्य स्पृष्ट आभ्यन्तरप्रयत्ने बाह्ये तु महाप्राण संवाराः, नादाः, घोषाः भवते। ठ वकार वकारस्य दन्तोष्ठम् आभ्यन्तरे स्पृष्टः बाह्ये तु अल्पप्राण संवाराः, नादाः, घोषाः भवते। ज भाषात्मकविकासे सहायकपाठ्यसहगामी क्रिया। वादविवादः, सद्यः भाषणं, प्रतियोगिता, अन्त्याक्षरी, भाषात्मकक्रीडा, निबन्धलेखनं, विचारगोष्ठी, कथालेखनं, समस्यापूर्तिः, गानं, चुटकुला, प्रहसनं, कथाकथनं, प्रदर्शनी, क्विजप्रतियोगिता, विद्यालयपत्रिका। संस्कृतशिक्षणं रुचिकरं, सुग्राह्यम्, आकर्षकञ्च कारयितुं दृश्यश्रव्यसाधनैः सह पाठ्यसहगामिक्रियाणामपि महत्त्वपूर्णस्थानमस्ति। पाठ्यपुस्तकेन सह कक्षाकक्षतः बहिः सञ्चालितान् गतिविधीन् पाठ्यसहगामिक्रिया उच्यते। आभिः क्रियाभिः बालकस्य सर्वाङ्गीणविकासो भवते। पाठ्येतरक्रियाः अद्य पाठ्यसहगामिक्रिया इति नाम्ना ज्ञायते तथा इमाः पाठ्यक्रमस्य अभिन्नाङ्गत्वेन स्वीक्रियन्ते। आचार्यात् पादमादते पादं शिष्यः स्वमेधया। पादं सब्रह्मचारिभ्यः पादं कालक्रमेण हि आचार्यः द्वे पञ्च ज्ञानं वितरते। द्वे पञ्च ज्ञानं छात्रः स्वमेधया जानीयात्। द्वे पञ्च ज्ञानं सब्रह्मचारिभ्यः प्राप्नोते। द्वे पञ्च ज्ञानं कालक्रमेण स्वाध्यायेन प्राप्नुवन्ते। पाठ्यक्रमसहगामिक्रियाणां महत्त्वम्। एकं शारीरिकविकासे सहायकक्रिया विभिन्नशारीरिकक्रियाभिः बालकानां शारीरिकविकासो भवते। द्वे वैयक्तिक आवश्यकतानां पूतो सहायकक्रियाः बालकान् आत्माभिव्यक्तेः आत्मानम्, अन्यान् वा अभिज्ञानस्य स्वकीयाः रुचयः विकसितकरणस्य, स्वकीयानि कार्याणि नियततिकरणस्य च अवसरः प्राप्तं भवते। त्रीणि सामाजिकावश्यकतानां पूर्ति सहायकक्रिया सामाजिकनियमानां सदाचारस्य च स्वीकृताङ्गानाम् अधिगमे बहुसाहाय्यानि भवन्ते। समाजसेवा, क्लव, समाजसेवायोजन, सहकारी क्रिया, स्काउटिंग, गाइडिंग, श्रमदानादिभिः क्रियाभिः छात्राः मिथः व्यवहारकरणम् अधिगम्यते। छात्रेषु वसुधैव कुटुम्बकं भावनायाः विकासो भवते। चत्वारि मनोवैज्ञानिकावश्यकतानां पूर्ति सहायकक्रिया छात्रेषु किशोरावस्थायाम् अतिरिक्तां शक्तिः भवते। आभिः क्रियाभिः तेषाम् अतिरिक्तशक्ति अन्येषु क्रियाकलापेषु स्थीयते, याः छात्राणां व्यक्तिगतविकासे सहायको भवन्ते। पञ्च नैतिकगुणानां विकासः एताभिः क्रियाभिश्छात्राः सेवा सहयोग सहानुभूते
सत्यता न्यायप्रियता धैर्य दृढ़ता आज्ञापालनादिगुणानां विकासो भवते। छात्रेभ्यः नैतिकमूल्यानाम् आत्मसात्करणस्य अवसरो मिलते। षट् नागरिकतायाः प्रशिक्षणं छात्रेषु पाठ्यसहगामी क्रियाभिः सुनागरिकतायाः विकासो भवते। सप्त विशिष्टरुचिनां विकासः पाठ्यसहगामी क्रियाभिः छात्रेषु विभिन्नविषयान् प्रति रुचिनां विकासो क्रियते। अष्ट अवकाशक्षणानां सदुपयोगः पाठ्यसहगामी क्रियाभिः छात्राः अवकाशकाले समयस्य सदुपयोगः कुर्वन्ते। नव अनुशासनस्थापने सहायकाः पाठ्यसहगामी क्रियाभिः छात्रेषु नेतृत्वभावनायाः उत्तरदायित्वभावनायाश्च विकासो भवते। विद्यालये अनुशासनस्थापने सारल्यं भवते। सांस्कृतिकविकासः राजनैतिकविकासः धार्मिकविकासश्च पाठ्यसहगामी क्रियाभिः भवन्ते। संस्कृतशिक्षणे पाठ्यसहगामी क्रियाणाम् उद्देश्यानि। एकं छात्राणां शब्दकोशे अभिवर्धनम्। द्वे छात्रेषु कल्पना तर्क निरीक्षणशक्तीनां विकासनम्। त्रीणि छात्रेषु आत्मविश्वासोत्पादनकरणम्। चत्वारि संस्कृतसाहित्यं प्रति रुच्युत्पादनम्। पञ्च छात्रेषु अभिव्यक्तिकौशलस्य विकासः। षट् छात्रेषु काव्यप्रेमस्य भवनायाः जागृतकरणम्। सप्त नैतिकमूल्यानां संवर्धनम्। अष्ट आत्ममूल्याङ्कनाय अवसरं दत्त्वा स्वकीयं परिकारं कर्तुं प्रेरणीयः। नव भाषणलेखनवाचनश्रवणपठनलेखनकौशलस्य विकासः। एकं शून्यं छात्राः शुद्धोच्चारणाय प्रेरणीयाः। एकं छात्रेषु सृजनात्मकशक्तेः उन्मेषकरणम्। पाठ्यक्रमसहगामिक्रियाणां साहित्यिकगतिविधयः। एकं वादविवादः कस्या अपि भाषायाः अध्यापनसमये छात्राणाम् अभिव्यक्तेः विकासनमेव सर्वप्रथमोद्देश्यं भवति। वादविवादेन छात्रः स्वविचारान् तर्काञ्च समुचितशैल्यां प्रकटयितुं समर्थो भवति। तस्य मौखिकाभिव्यक्तिः सशक्ता भवति। श्रवणकौशलस्य विकासो भवति। अनेन छात्राणां चिन्तनतर्कनिरीक्षणस्मरणसंश्लेषणविश्लेषणादयः प्रशिक्ष्यन्ते। तेषां शब्दकोशे वृद्धिः भवति। वादविवादस्य कृते विषयाणां चयनं बालकानां शारीरिकमानसिकस्तरानुसारेण करणीयम्। विषयं निर्धारयित्वा अभ्यासस्य कृते पर्याप्तसमयः प्रदानीयः। विषयस्य पक्षविपक्षयोः विचारान् प्रकटयितुं छात्राः प्रेरणीयाः। वादविवादे एकः पक्षः अपरपक्षस्य मतं खण्डयितुं प्रयासं करोति। कुशलनिर्णायकैः विषयवस्तुप्रतिपादनशैली भाषादीनामाधारेण मूल्याङ्कनं क्रियते। द्वे सद्यः भाषणम् एका कला वर्तते। अनेन वक्ता क्रमबद्धतया सुसम्बद्धतया च स्वविचारान् प्रकटयितुं सक्षमो भवति। तस्य मौखिक अभिव्यक्तिः सशक्ता भवति। प्राथमिकमाध्यमिकस्तरयोः छात्राः स्वरुच्यनुसारं विषयमधिकृत्य भाषणानि सज्जीकुर्वन्ति, सहर्षेण वदन्ति च। संस्कृतविदुषः विद्यालयेषु आमन्त्र्य बालकानां स्तरानुसारं सरलसंस्कृते विविधविषयेषु व्याख्यानमाला आयोजनीयाः। सरलसंस्कृते सद्यः भाषणं श्रुत्वा छात्रेषु श्रवणकौशलस्य विकासो भविष्यति। स्वविद्यालये सम्भाषणशिबिराणामायोजनं करणीयम्। छात्रेभ्यः भाषणविषयः पूर्वं निर्धार्य अभ्यासाय समयं दत्त्वा निश्चितदिवसे सद्यः भाषणस्य आयोजनं करणीयम्। छात्रैः भाषणरटनापेक्षया स्वभाषायामभिव्यञ्जनीयम्। अनेन मौलिक अभिव्यक्तेः विकासो भवति। त्रीणि प्रतियोगिता विद्यालये राष्ट्रीय अन्तराष्ट्रीय महत्त्वस्य विषयेषु निबन्धवादविवादसामान्यज्ञान प्रतियोगिताः आयोजितं कर्तुं शक्यते। प्रतियोगिताभिः छात्राणां भाषणशक्तेः तर्कशक्तेः मानसिकशक्तेश्च विकासो भवति। चत्वारि अन्त्याक्षरी संस्कृतक्षेत्रे एषा क्रीडा अतिप्राचीनकालादारम्भ प्रचलते। इदानीमपि संस्कृतविद्यालयेषु महाविद्यालयेषु विश्वविद्यालयेषु अखिलभारतीयस्तरे च प्रचलत्येव। एषा क्रीडा न केवलं छात्राणाम् अपि च अध्यापकानां विदुषाञ्च रमणीया मनोहरा च अस्ति। प्रारम्भादेव अध्यापकाः छात्रान् संस्कृतगीतश्लोकसुभाषितादीनि कण्ठस्थीकरणाय प्रेरयते। विद्वानध्यापकः अस्याः सञ्चालनं दिशते। तस्य श्लोकस्य अन्तिमपादे विद्यमानमन्तिमवर्णं स्वीकृत्य अन्यस्मिन् वर्गे विद्यमानः एकः छात्रः वदति। अनन्तरमन्यस्मिन् वर्गे विद्यमानम् अन्तिमवर्णं स्वीकृत्य श्लोकं वदति। अनया क्रीडया छात्रेषु संस्कृतसाहित्यं प्रति रुचेः वृद्धिर्भवति। पञ्च भाषात्मकक्रीडा वर्तमानकाले शिक्षाध्यापने क्रीडा अपि प्रमुखं स्थानं निर्वहते। क्रीडाभिः छात्रजीवने समूलतया परिवर्तनमानेतुं शक्यते। भाषाक्षेत्रे अपि अनन्त्यकथारचनम् अपूर्णकथापूरणम् इत्यादीनां क्रीडानां माध्यमेन भाषणाभ्यासः कारयितुं शक्यते। संस्कृतप्रश्नोत्तरी संस्कृतसाहित्यस्य पूर्वनिर्धारितं पक्षं स्वीकृत्य शिक्षकः छात्राणां समक्षं प्रश्नान् प्रस्तौति।
यथा कालिदासेन कति नाटकानि रचितानि। 3 अभिज्ञानशाकुन्तले कति पात्राणि सन्ति। 12 दीपशिखा पदेन सह कः कविः प्रसिद्धः। कालिदासः इत्यादयः। 6 निबन्धलेखनं निबन्धलेखनस्य प्रतियोगिता आयोजनं कृत्वापि संस्कृताध्यापनं रुचिकरं कर्तुं शक्यते। अनेन छात्रेषु स्वाध्यायप्रवृत्तिः, पठनपूर्वक अवगमनस्य योग्यता, लिखिताभिव्यक्तेः क्षमतायाश्च विकासो भवति। निबन्धशीर्षकाणां चयनं छात्राणां स्तरानुसारमेव करणीयम्। 7 विचारगोष्ठी छात्राणां तर्कशक्तेः वाचनशक्तेः विकासाय विद्यालयेषु विचारगोष्ठीनाम् आयोजनं क्रियते। अस्यां छात्राणां कृते विचारविनिमयस्य अवसरो भवति। छात्राः शङ्कानां समाधानाय परस्परं प्रश्नान् पृच्छन्ते। आमन्त्रितविदुषां विचारैः लाभान्विता अपि भवन्ति। 8 कथालेखनं श्रवणकौशलस्य विकासाय अध्यापकः कथाः श्रावयेत् इति महत्त्वपूर्णमस्ति। भाषणाभ्यासनिमित्तम् अध्यापकेन बालकानां मुखात् कथाः वाचनीयाः। अध्यापकेन संस्कृते कथाचित्राणां साहाय्येन लघुवाक्येषु हितोपदेशपञ्चतन्त्र इत्यादयः कथाः प्रस्तोतव्याः। कथावाचनस्य कारयितव्याः। उच्चस्तरस्य छात्राः कथालेखनाय अपि प्रेरणीयाः। 9 समस्यापूर्तिः प्राचीनकाले शास्त्रार्थः तर्कवितर्कैः सह कवीनां प्रतिभायाः निकषः समस्यापूर्तिरपि आसीत्। अस्यां क्रीडायां छात्रेभ्यः कामपि समस्यां दत्त्वा परीक्षकः श्लोकरचनायाः कृते प्रेर्यते। तथा च कस्यापि श्लोकस्य चरणद्वयं दत्त्वा अन्तिमचरणद्वयस्य पूर्तिकरणाय आदिशते। एषा क्रीडा छात्रेषु काव्यसर्जनयोग्यतायाः विकासं करोति। क्रीडायां समस्यापूर्ति कुर्वन्तः ते श्रेष्ठकवयः अपि भवितुं शक्नुवन्ति। संस्कृतं प्रति अनुराग अपि जायते। 1 गानं छात्राः नृत्यसङ्गीतमाध्यमेन लोकसंस्कृतेः, लोकगीतानां, लोकनृत्यानां ज्ञानं प्राप्नोति। ते अन्यदेशानां संस्कृतेः ज्ञानं प्राप्नोति। संस्कृतगीतानां समवेतस्वरेण कक्षायाम् अभ्यासं कारयेत्। अध्यापकैः छात्राः गीतं कण्ठस्थीकरणाय प्रेरणीयाः। विद्यालये संस्कृतगीतानां प्रतियोगितायाः आयोजनमपि करणीयम्। संस्कृतगीतानां गायनेन छात्राः लययति गतिभिः परिचिताः भवन्ति। संस्कृतकाव्ये रुचिरुत्पन्ना भवति। 1 प्रहसनम् अध्यापकः छात्रान् सरलसंस्कृते विनोदकर्णिकाः श्रावयति। तान् च संस्कृते विनोदकर्णिकाः पाठनाय श्रवणाय च प्रेरयेत्। अनया क्रीडया छात्रेषु संस्कृतं प्रति रुचिरुत्पन्ना भविष्यति। कतिपयाः विनोदकर्णिका अत्र प्रस्तूयन्ते। पिता पुत्र वद रामराज्ये जनाः स्वस्वगृहेषु तालकं कथं न आरोपयन्ति स्म। पुत्रपितः वार्तेयमस्ति यत् तदा तालकस्य आविष्कार एव न जातः। 1-2 कथाकथनं भाषाशिक्षणे कथानां महत् स्थानम् अस्ति। छात्राणां कल्पनाशक्तिः वर्धिता भवति। उच्चस्तरस्य छात्राः कथालेखनाय अपि प्रेरणीयाः। 1-3 प्रदर्शनी छात्रैः काचन परियोजना यथा कस्यापि देशस्य राज्यस्य वा विस्तृतमध्ययनं कस्यापि विशिष्टयभिकरणस्य कार्याणाम् अध्ययनं। येषां कृते चित्राणि, चार्टपत्राणि, प्रतिरूपाणि, लेखादि, फोटोग्राफ निर्मीयन्ते तेषां प्रदर्शनीम् आयोजितं कर्तुं शक्यते। 1-4 क्विज प्रतियोगिता शिक्षकः छात्रान् सरलसंस्कृते विनोदकर्णिकाः क्विजः श्रावयते। तान् च संस्कृते विनोदकर्णिकाः शब्दक्रीडादि पठनाय श्रवणाय च प्रेरयेत्। अनया क्रीडया छात्रेषु संस्कृतं प्रति अनुरागाः उत्पन्ना भविष्यति। सन्धि समास प्रत्यय उपसर्गादिभिः सम्बद्धानि चक्राणि प्रस्तुत्य प्रश्नान् पृष्ट्वा आभिः क्रियाभिः छात्राः स्वसांस्कृतिकमूल्यानां ज्ञानप्राप्तये समर्थाः भवन्ति। 1-5 विद्यालयपत्रिका विद्यालयैः स्वकीयाः पत्रिका प्रकाशिताः करणीयाः। तेन छात्राः विद्यालयानां समस्याभिः सुविधाभिः अवगताः भवन्ति। छात्रेषु सर्जनात्मकलेखनस्य योग्यतायाः विकासं भवति। पत्रिकायाः कृते सम्पादकमण्डलेषु छात्रप्रतिनिधयः अपि भवेत्। छात्राणाम् उत्साहवर्धनाय प्रशस्तिपत्राणां पुरस्काराणां च व्यवस्था अपि भवेत्। अनया पत्रिकया छात्रेषु लेखनकौशलस्य विकासो भवति। भाविजीवने तेषु कतिपयाः छात्राः उत्तमलेखकाः साहित्यकाराश्च अपि भवितुं शक्यते। 1-6 प्रहेलिका कूटार्थः संस्कृते प्रहेलिका प्रस्तुत्य छात्राः तासाम् उत्तराणि वक्तुं निर्दिश्यन्ते। यः सर्वाधिकानि उत्तराणि ददाति स एव विजयी भवति। अनया क्रीडया छात्रेषु संस्कृत अवगमनस्य क्षमतायाः विकासो भवति। ते सम्यग्रूपेण चिन्तयित्वा विवेकेन उत्तरमन्वेष्टुं प्रयत्नं कुर्वन्ति। संस्कृतकाव्यं प्रति छात्राणाम् आकर्षणमपि वर्धते।
यथा एकम् अपादो दूरगामी च साक्षरो न च पंडितः आमुखः स्फुटवक्ता च यो जानाति स पंडितः। उत्तरपत्रम् 2 वृक्षाग्रवासी न च पक्षिराजः त्रिनेत्रधारी न च शूलपाणिः त्वग्वस्त्रधारी न च सिद्धयोगी जलं च बिभ्रन् घटो न मेघः। उत्तर नारिकेलम्